एव विशेषो भवतु। आज्यस्य विशेषणं भवति निर्गुणत्वं। निर्गुणत्वविशिष्टम् आज्यम् अतिदिश्यताम् इति पृष्टम्। न च आज्यपृष्ठभावेन यावत् प्राकृतं निर्गुणत्वं, प्राकृतं नाम प्रकृतौ विद्यमानं, प्राकृतं निर्गुणत्वम् आयाति। आज्यपृष्ठभावेन निर्गुणत्वं, निर्गुणत्वं कुत्र अस्ति? आज्यस्य विशेषणत्वेन अस्ति, विशेषणरूपेण अस्ति। तदेव वदति निर्गुणत्वम् आयाति तावदेव अस्य विधानात्। कस्य विधानात्? पृषत्वस्य विधानात् विकृतौ। निर्गुणत्वविशिष्टम् आज्यं यदा अतिदिश्यते तस्मिन् सन्दर्भे पृषत्वस्य विधानं क्रियते चेत् किं भवति? प्रकरणं सम्भवति। निर्गुणत्वस्य समाधानं दीयते अग्रे। निर्गुणत्वस्य अविहितत्वेन पाणिकण्डूयनवत् अनङ्गत्वात् विकृतेः तदाकाङ्क्षा भावा। विकृतिः आकाङ्क्षति। कम् आकाङ्क्षति? प्रकृतौ यस्य विधानमस्ति तम् आकाङ्क्षति। प्रकृतौ विधानं नास्ति चेत् विकृतौ तद्विषये आकाङ्क्षा न, विहितविषये एव आकाङ्क्षा। प्रकृतौ किमस्ति? निर्गुणत्वं न विहितम्, अर्थात् सिद्धम्। शते 50 न्यायः इति। 100 रूप्यकाणि सन्ति नाम अर्थात् 50 रूप्यकाणि अवश्यं। तद्वदेव निर्गुणत्वं तर्हि विहितं नास्ति। निर्गुणत्वं विहितं नास्ति चेत् तद्विषये विकृतौ आकाङ्क्षा न भवति। तर्हि दृष्टान्तः दीयते पाणिकण्डूयनवत्। अत्र चित्रे अन्यः विचारः अस्ति, प्रातःकालीनविचारः। किम्? उत्पवनस्य अपूर्वं किम् इत्युक्ते पूर्वं प्रातःकाले चित्रं नागतम्, अतः अयं श्लोकः नागतः। प्रोक्षणजन्यम् अपूर्वं साध्यं भवति वा प्रधानजन्यम् अपूर्वं साध्यं भवति वा इति विचारः आसीत्। किम् अपूर्वं कल्पनीयम् इत्युक्ते प्रोक्षणजन्यम् अपूर्वमेव कल्पनीयं सन्निकर्षात् इति। लोकेपि अयं न्यायः अस्ति, अर्कमधुन्यायः इति। अर्के चेत् मधु विन्देत, किमर्थं पर्वतं व्रजेत्, खलु? नाम किं? कः अर्थः? अर्कः नाम सूर्यः। सूर्ये मधु लभ्यते वा? कार्पास वृक्षः, वृक्षविशेषः। कार्पास वस्त्रं, कार्पास वस्त्रार्थं यत् कार्पासः अपेक्षते, कः कार्पासः? तस्य जनकः वृक्षः, कार्पासवृक्षः। कार्पासवृक्षः कुत्र भवति? उपवने भवति, नाम पार्श्वे एव, गृहस्य पार्श्वे एव, पर्वतप्रदेशे पर्वतप्रान्ते न भवति। तर्हि तत्रैव किमस्ति? मधु अस्ति। तत्रैव गृहस्य पार्श्वे एव यदि मधु लभ्यते, किमर्थं पर्वतं दूरं मधु अन्वेषणं? तर्हि विप्रकृष्टस्य विषये इच्छा न भवति, प्रयत्नगौरवं भवति। अत्रापि प्रयत्नगौरवम् अस्ति। दूरस्थ अपूर्वं कल्प्यते चेत् प्रयत्नगौरवम्, अतः समीपस्थम् अपूर्वम् इति विचारः। गम्यताम्? नेक्स्ट एतत् ज्योतिष्ठोमसमये दीक्षा स्वीक्रियते मानेन। दीक्षां स्वीकृत्य तदा कण्डूति आपनोदनं कर्तव्यं। तदा केन कर्तव्यम् इत्युक्ते कृष्णविषाणस्य शृङ्गं स्वीकृत्य, विषाणं स्वीकृत्य, हस्तेन न कर्तव्यं। कण्डूतिः यदा भवति तस्याः अपनोदनं हस्तेन न कर्तव्यं। केन कर्तव्यं? कृष्णस्य शृङ्गं स्वीकृत्य, कृष्णविषाणा इति उच्यते। विषाणात् वा
तदेव उक्तं कृष्णविषाणया कण्डूयते इति विधानमस्ति कुत्र। अनन्तरं किम्, कृष्णविषाणायाः निक्षेपः क्रियते तदा इत्युक्ते नीतासु दक्षिणेषु चात्वाले कृष्णविषाणां प्रास्यति। नीतासु दक्षिणासु नाम दत्तासु दक्षिणा यदा दीयते तदा चात्वाल नामके गर्ते कृष्णविषाणायाः प्रासनं कर्तव्यं। त्यागः, विषाणां प्रास्यति, प्रासनं नाम त्यागः, त्यागः कर्तव्यः। तर्हि अनन्तरं किं कर्तव्यं, दानोत्तरं यदा खण्डूतिः भवति चेत् विषाणां नास्ति, हस्तेन कर्तव्यं खलु। यदा खण्डूतिर्भवति कर्तव्यं, किञ्चित् सोढुं शक्यते, बहु भवति तदा किं कर्तव्यं, हस्तेन कर्तव्यं। तो ये कृष्णविषाणायाः प्राप्तिर्नास्ति, त्यागो जाता, तर्हि हस्तेन खण्डूतिः, हस्तेन कण्डूयनं कर्तव्यम् इति केन आगतम्, अर्थात् सिद्धं। विषाणा नास्ति अतः हस्तेन क्रियते इत्यागतम्, अर्थात्, अर्थात् प्राप्तम्। अर्थात् प्राप्तं नाम दीनो देवदत्तः दिवा न भुङ्क्ते, ज्ञायते वा, अस्ति कः विचारः। देवदत्तस्य पीनत्वं रात्रिभोजनं विना अनुपपन्नं, गा अभुञ्जानस्य देवदत्तस्य पीनत्वं रात्रिभोजनं विना अनुपपन्नम् इति रात्रिभोजनं कल्प्यते। तद्वदेव अर्थात् सिद्धं। कण्डूति अपनोदनार्थं किं विषाणा नास्ति, दूरीकरणं कथम्, अर्थात् सिद्धम्। अनन्तरं द्विरात्रम् इति यागविशेषः, तत्र किं भवति इत्युक्ते दिनद्वये सोमयागः चलति। सोमयागः प्रथमदिनेपि दक्षिणादानं क्रियते, द्वितीयदिनेपि परन्तु किं क्रियते इत्युक्ते कृष्णविषाणायाः प्रासनं प्रथमं, त्यागः न क्रियते। किमर्थं, द्वितीयदिनेपि विधिरस्ति कृष्णविषाणे, प्रथमदिने त्यागः क्रियते, द्वितीयदिने प्राप्तिर्न भवति, द्वितीयदिनेपि यागः चलति। तर्हि किं कर्तव्यं, प्रथमदिने यदा कण्डूतिर्भवति दक्षिणादान उत्तरकालेपि अर्थात् प्राप्तमस्ति, हस्तेन कर्तव्यं, परन्तु अर्थात् प्राप्तस्य पितो कृष्णविषाणया प्रथमदिने दानं क्रियते चेदपि किमर्थम्, अर्थात् प्राप्तस्य प्रवेशो नास्ति। प्रकृतौ येषाम् अर्थात् प्राप्तिः तेषां प्राप्तिर्नास्ति, न स्वीक्रियते। तदेव उच्यते, पश्यतु, निर्गुणत्वस्य अविहितत्वेन पाणिकण्डूयनवत् अनङ्गत्वात् विकृतेः तदाकाङ्क्षा भावात्। पाणिकण्डूयनवत् इति दृष्टान्तः दत्तः। पाणिकण्डूयनं किं जातम्, अर्थात् सिद्धं खलु। दक्षिणादानानन्तरम् अर्थात् प्राप्तमस्ति पाणिकण्डूयनं खलु, तस्य विकृतौ निवेशो नास्ति, अर्थात् सिद्धस्य विकृतौ निवेशो नास्ति इत्यत्र उदाहरणं। प्रकृतौ विहितस्यैव विकृतौ अपि निवेशः, प्रकृतौ विधानमस्ति वा तर्हि तेषां प्रवेशो भवति विकृतं, प्रकृतौ विधानं नास्ति अर्थात् प्राप्तं तर्हि विकृतिं प्रति प्रवेशो नास्ति। तदर्थं दृष्टान्तः दत्तः। तथा सति ज्योतिष्ठोमे दक्षिणादानसमये विहितकृष्णविषाणात्यागस्य द्विरात्रादिषु चोदकप्राप्तस्य प्रथमे अननुष्ठानम्। प्रथमदिने द्विरात्रं नाम दिनद्वये सोमयागश्चलति, तत्र किं कर्तव्यं, तथा सति ज्योतिष्ठोमे सोमयागे, ज्योतिष्ठोमः नाम सोमयागः, तस्मिन् सोमयागे दक्षिणादानसमये विहितकृष्णविषाणात्यागस्य, कृष्णविषाणात्यागः वीतः नीतासु दक्षिणासु इति वाक्येन खलु, द्विरात्रादिषु चोदकप्राप्तस्य,
द्विरात्रे किं जातम्? अतिदेशात् प्राप्तम्। द्विरात्रं नाम दिनद्वये सोमयागः चलति। प्रथमदिनेपि दक्षिणा दीयते। दक्षिणादानोत्तरं किं कर्तव्यं? चात्वालनामके गर्ते कृष्णविषाणायाः प्राशनं कर्तव्यं। परन्तु त्यागः कर्तुं न क्रियते। त्यागः न क्रियते, कर्तुं न शक्यते। किमर्थं? द्वितीयदिनेपि अपेक्षा अस्ति। प्रथमे दिने अननुष्ठानम्, उत्तरे अह्नि दक्षिणादानपूर्वकालीनैः पदार्थैः कृष्णविषाणकण्डूयनस्य शास्त्रविहितत्वेन अपेक्षितत्वात्। किमर्थं? द्वितीयदिनेपि अपेक्षा अस्ति। द्वितीयदिनेपि सोमयागः चलति। सोमयाग अवसरे पाणिकण्डूयनं न कर्तव्यम्। उत्तरे अह्नि मन द्वितीयदिने दक्षिणादानपूर्वकालीनैः पदार्थैः। दक्षिणादानात् पूर्वं किं कर्तव्यं? हस्तकण्डूयनं न कर्तव्यं खलु। कृष्णविषाणकण्डूयनं कर्तव्यं। पदार्थैः कृष्णविषाणकण्डूयनस्य शास्त्रविहितत्वेन, शास्त्रेण विहितमस्ति कृष्णविषाणया कण्डूयते इति शास्त्रेण। अतः अपेक्षितत्वात्। ज्योतिष्ठोमे च दक्षिणादानोत्तरकालं पाणिकण्डूयनं दृष्टमपि द्विरात्रादिषु प्रथमे अह्नि अनुष्ठीयमानैः दक्षिणादानोत्तरकालीनैः पदार्थैः न अपेक्षते। तस्य प्रकृतौ अर्थसिद्धत्वेन अशास्त्रीयत्वात्। अशास्त्रीयत्वात् नाम शास्त्रीयं नास्ति, विहितं नास्ति, शास्त्रविहितं नास्ति पाणिकण्डूयनं। किमुक्तं? ज्योतिष्ठोमे दक्षिणादानोत्तरकालं, दक्षिणादान समनन्तरं यदा दक्षिणा दीयते अनन्तरं किं क्रियते? पाणिकण्डूयनं दृष्टम्। हस्तेन कण्डूत्यपनोदनं कर्तव्यं। परन्तु द्विरात्रादिषु दिनद्वये यदा सोमयागः चलति तदा प्रथमे अह्नि दिने अनुष्ठीयमानैः दक्षिणादानोत्तरकालीनैः पदार्थैः। दक्षिणादानोत्तरकालं किम उत्तरं किं क्रियते? वस्तुतः त्यागः क्रियते, परन्तु न अपेक्षते, न क्रियते। तस्य प्रकृतौ अर्थसिद्धत्वेन अशास्त्रीयत्वात्। तस्य नाम पाणिकण्डूयनस्य तत् किमस्ति? प्रकृतौ अर्थात् सिद्धम्, अर्थात् प्राप्तम्। अतः तस्य किमर्थम् अर्थात् प्राप्तम्? अशास्त्रीयत्वात्, विहितं नास्ति। तर्हि अनेन किं ज्ञातं? प्रकृतौ येषां विधानमस्ति तेषामेव विकृतौ स्वीकारः। तर्हि किं निर्गुणत्वं किमस्ति? प्रकृतौ विहितं नास्ति, केवलम् आज्यं विहितं, निर्गुणत्वं विहितं नास्ति। तर्हि निर्गुणत्वस्य प्राप्तिरपि न भवति खलु। एतत् किञ्चित् वक्तुम् एवं बहु उक्तम्। अत्र प्रायः घट्टत्रयमस्ति। लिङ्गविचारसमये ईशताधिक्यमस्ति, अनन्तरं सोमेने जेत पदद्वयमेव अस्ति खलु। षट् अक्षराण्येव सन्ति खलु। तथापि किमस्ति? बहु विचारः, महान् विचारः भवति खलु। एवं प्रकरणस्थानेपि बहु विस्तृतविचारः खलु। अतः ईषत् श्रमेण श्रोतव्यं। श्रमः भवति तथापि श्रोतव्यं। किन्तु प्रथमदिनेपि क्रियते। यदा सोमयागः दिनद्वये भवति तस्मिन् दिने प्रथमदिनेपि क्रियते, द्वितीयदिनेपि क्रियते। कृष्णविषाणा नास्ति। दक्षिणादानोत्तरं त्यागः कर्तव्यः आसीत्, परन्तु द्वितीयदिने क्रियते। किमर्थं? द्वितीयदिनेपि अपेक्षा अस्ति। प्रथमदिने दक्षिणा दत्ता, परन्तु कृष्णविषाणायाः त्यागः न क्रियते। केवलं यदा एकस्मिन् दिने सोमयागः क्रियते तस्मिन् दिने दक्षिणादानोत्तरं त्यागः क्रियते। यदा दिनद्वयं सोमयागः चलते तदा प्रथमदिने कृष्णविषाणायाः त्यागः न क्रियते। किमर्थं? द्वितीयदिने अपेक्षितमस्ति कृष्णविषाणया कण्डूयते इति विधिरस्ति। यदा प्रथमदिने त्यागः क्रियते द्वितीयदिने अन्यत् स्वीकर्तव्यम्, अन्यत् नास्ति, एकमेव विषाणमस्ति खलु। अतः द्वितीयदिने एव त्यागः क्रियते। तिरात्रादिषु तृतीयदिने त्यागः क्रियते। एवम् अन्तिमदिने एव त्यागः, प्रथमदिने त्यागो नास्ति। तर्हि किं कर्तव्यं? हस्तेन कण्डूतिः न क्रियते, कण्डूयनं न क्रियते। किमर्थं? कृष्णविषाणा अस्ति पार्श्वे, यदस्ति तेन एव क्रियते।
उत्तरे अहनि एतत् जातं खलु उत्तरे अहनि दक्षिणादानपूर्वकालीनैः पदार्थैः कृष्णविषाणकण्डूयनस्य शास्त्रविहितत्वेन अपेक्षितत्वात्। अत्र स्पष्टमुक्तम् उत्तरे अहनि द्वितीयदिने किमस्ति दक्षिणादानपूर्वकालीनैः दक्षिणादानात् पूर्वं किं क्रियते पूर्वकालीनैः पदार्थैः कृष्णविषाणकण्डूयनस्य कृष्णविषाणया एव कण्डूयनं कर्तव्यं कण्डूयनस्य शास्त्रविहितत्वेन शास्त्रेण विहितमस्ति अतः अपेक्षितत्वात् तस्यैव अपेक्षा अस्ति प्रथमदिने त्यागः न क्रियते ज्योतिष्ठोमे च दक्षिणादानोत्तरकालं पाणिकण्डूयनं दृष्टमपि द्विरात्रादिषु प्रथमे अहनि द्विवारं जातं वा एवं निर्गुणत्वस्य अविहितत्वेन विकृतेः तदपेक्षा नास्ति तर्हि प्रकृतविषये किं जातं सः पृष्टवान् प्रश्नं कृतवान् निर्गुणत्वं यदा आज्यपृष्ठभावेन आयाति निर्गुणत्वस्य स्थाने चित्रतायाः विधानं करोतु प्रकरणं भवति यथा कादिरत्वस्य स्थाने औदुम्बरत्वस्य विधानं कृतं प्रकरणं जातम् अत्रापि प्रकरणं भवति इति प्रश्नः आसीत् खलु प्रकरणं न भवति किमर्थं निर्गुणत्वस्य अविहितत्वेन प्रकृतौ निर्गुणत्वं विहितं नास्ति तेन किं जातं विकृतेः तदपेक्षा नास्ति खलु महान् प्रपञ्चः कृतः एतावता कृष्णविषाणीय इत्यादिकम् उक्त्वा किं कः विचारः प्रकृतौ विहितं नास्ति चेत् विकृतौ तस्य प्राप्तिर्न इत्येव विचारः तदेव उच्यते निर्गुणत्वस्य अविहितत्वेन प्रकृतौ निर्गुणत्वं विहितं नास्ति केवलम् आज्यं विहितम् अतः विकृतेः तदपेक्षा नास्ति निर्गुणत्वविषये अपेक्षा नास्ति आकाङ्क्षा नास्ति तस्मात् उभयाकाङ्क्षायाः असम्भवात् पृषदाज्यस्य न प्रकरणविनियोगः सम्भवति खलु तर्हि पृषदाज्येन अन्याजान् यजति इत्यत्र प्रकरणं प्रमाणं न भवति इति अलम् अतिविस्तरेण विस्तारेण उक्त्वा अलम् अतिविस्तरेण इति उक्तं खलु बहु विस्तारं न कुर्मः अनन्तरं तत्सिद्धं महाप्रकरणं प्रकृतौ एव विनियोजकं बहुधा उक्तं महाप्रकरणं कुत्र भवति प्रकृतौ भवति विकृतौ तु तर्हि विकृतौ न भवति वा केवलं प्रकृतौ एव भवति वा नास्ति तौ अपि भवति कुत्र भवति विकृतौ तु यत् प्राकृतदृष्टार्थ अङ्ग अनुवादेन विधीयते तस्य विनियोजकं न तु केवलं विधीयमानस्य अपूर्वाङ्गस्य केवलम् अपूर्वाङ्गं नाम अपूर्वं नाम अदृष्टम् अङ्गम् इति वा अपूर्वाङ्गं न पूर्वम् अपूर्वं नाम प्रकृतौ नास्ति यद् नास्ति केवलं विकृतौ एव अस्ति नाम नूतनम् अङ्गम् इत्यर्थः प्रकृतौ अविद्यमानं विकृतौ विद्यमानम् अपूर्वम् अङ्गं न पूर्वम् अपूर्वम् अत्र अदृष्टम् इति नास्ति यत् नूतनम् अङ्गं भवति तस्य अन्वयः कथं स्थानप्रमाणेन तदेव उच्यते विकृतौ तु यत् प्राकृताङ्ग दृष्ट अर्थ अङ्गानुवादेन दृष्टार्थं विकृतौ तु यत् प्राकृत दृष्टार्थ अङ्गानुवादेन दृष्टार्थः दृष्टार्थमङ्गं किम् उदाहरणं किं दत्तं दृष्टार्थमङ्गं दृष्टार्थम् अङ्गम् अनूद्य विधातव्यं बहुधा श्रुतं ह्यः श्रुतं खलु रूपः दृष्टादृष्टसंस्कारगणः इत्युक्तं खलु तर्हि दृष्टांशोऽपि अस्ति अदृष्टांशोऽपि अस्ति तर्हि दृष्टांशं स्वीकृत्य उच्यते दृष्टार्थमङ्गं नाम यूपः दृष्टार्थम् अङ्गं नाम यूपः यूपम् अनूद्य यद्विधीयते किं विधीयते औदुम्बरत्वं विहितं खलु तत् केन प्रमाणेन विनियोजकं भवति विनियुक्तं भवति प्रकरणप्रमाणेन तदेव उक्तं तस्य विनियोजकं प्रकरणम् अत्र अपूर्वमङ्गम् इत्यत्र विवरणं दत्तं किम् आमनहोमस्य ग्रन्थेपि भवति पश्यामः
न तु केवलं विधीयमानस्य अपूर्वाङ्गस्य। केवलं नाम प्रकृतितः एकमङ्गं नागतं, किमपि अङ्गं नागतम् इति चिन्त्यताम्। केवलं नूतनतया विकृतिपार्श्वे, विकृतिप्रधानस्य पार्श्वे नूतनम् अङ्गं पठितं चेत् तस्य विनियोगः कथम् इत्युक्ते प्रकरणेन तु न भवति, स्थानप्रमाणेन भवति। तर्हि प्रकरणविनियोगः स्थानद्वये भवति। कुत्र? यत्र उभयाकाङ्क्षा नाम प्रकृतौ भवति, विकृतौ अपि प्राकृताङ्ग अनूद्य यद्विधीयते खलु, एवं स्थानद्वये प्रकरणं भवति इति जातम्। अनन्तरम् अन्यद् उदाहरणं दीयते। यत्तु विकृतौ अपि प्राकृतधर्मानुवादेन विधीयमानयोः धर्मयोः अन्तराले अपूर्वमपि अङ्गं केवलं पठ्यते, तदपि प्रकरणेन विनियुज्यते। तृतीयम् उदाहरणं किं? यत्तु विकृतौ अपि प्राकृतधर्मानुवादेन विधीयमानयोः धर्मयोः अन्तराले, नाम प्रकृतितः एकम् अङ्गम् आगतं, तदनूद्य किञ्चित् विहितम्, एकं जातम्, अनन्तरं द्वितीयम् अङ्गं तूष्णीं पठितम्, अनन्तरं तृतीयम् अङ्गमस्ति, तदपि प्रकृतितः आगतं, तदनूद्य विहितं। यदा खादिरत्वम् अनूद्य यूपमनूद्य औदुम्बरत्वस्य विधानं यथा कृतं, तादृशम् अङ्गद्वयमस्ति। एतदपि औदुम्बरत्वविधानवद्, तृतीयमपि औदुम्बरत्वविधानवद् अस्ति, मध्ये तूष्णीम् एकम् अङ्गं पठितं। तत् केन प्रमाणेन विनियुज्यते इत्युक्ते प्रकरणप्रमाणेन। विकृतौ अपि प्राकृताङ्गम् अनूद्य एकं विहितं, प्राकृताङ्गम् अनूद्य तृतीयं विहितं, मध्ये किञ्चित् पठितमस्ति, तस्य ग्रहणं केन प्रमाणेन इत्युक्ते प्रकरणप्रमाणेनैव भवति। यत्र उदाहरणं दीयते। यत्तु विकृतौ अपि प्राकृतधर्मानुवादेन औदुम्बरत्ववत् प्राकृतधर्मानुवादेन विधीयमानयोः धर्मयोः, नाम अङ्गद्वयं विहितं, प्रथमम् अङ्गं तृतीयम् अङ्गम्, एतद्वयं विहितं, धर्मयोः अन्तराले नाम मध्ये अपूर्वमपि अङ्गं केवलं पठ्यते। तूष्णीं पठितं, तत्र प्राकृतम् अङ्गम् अनूद्य किमपि न विहितं, तूष्णीम् एकम् अङ्गं पठितमस्ति, नूतनम् अङ्गं, तदपि प्रकरणेन विनियुज्यते, प्रकरणप्रमाणेन विनियुक्तं भवति। यद्यपि विकृतेः कथं भावाकाङ्क्षायाः प्राकृतैः एव अङ्गैः शाम्यते, तथापि यत्र प्राकृताङ्गानुवादेन धर्मविधानं तत्र तद्विधानं यावत् भवति तावत् कथं भावाकाङ्क्षा न निवर्तते। यद्यपि विकृतेः कथं भावाकाङ्क्षा, विकृतिप्रधानस्य आकाङ्क्षा का आकाङ्क्षा? कति आकाङ्क्षाः सन्ति विकृतिप्रधानस्य? तिस्रा आकाङ्क्षा। भावना इत्युक्ते तिस्रा आकाङ्क्षा खलु, साध्यं साधनम् इति कर्तव्यता इति। कथं भावाकाङ्क्षा नाम आकाङ्क्षा त्रयमेव अस्ति खलु, किं? साध्यं साधनम् इति कर्तव्यता। तर्हि कथं भावाकाङ्क्षा नाम का? इति कर्तव्यता आकाङ्क्षा खलु, किं केन कथम् इति आकारः प्रदर्शितः। भावनायाः आकाङ्क्षात्रयं किं भावयेत्, केन भावयेत्, कथं भावयेत् इति। साध्याकाङ्क्षा साधनाकाङ्क्षा इति कर्तव्यता आकाङ्क्षा, तस्यैव आकारः प्रदर्शितः अग्रे, किं केन कथम् इति। तर्हि कथं भावाकाङ्क्षा नाम इति कर्तव्यता आकाङ्क्षा, तदेव उच्यते। यद्यपि विकृतेः कथं भावाकाङ्क्षा नाम इति कर्तव्यता आकाङ्क्षा प्राकृतैः एव अङ्गैः शाम्यति। प्रकृतितः यदा अङ्गम् अतिदिष्टं तेनैव प्रधानस्य आकाङ्क्षा शान्ता भवति। यद्यपि तथापि यत्र प्राकृताङ्गानुवादेन धर्मविधानं नाम औदुम्बरत्वं स्वीक्रियताम्। उदाहरणं विना पङ्क्तिः मनसि न गच्छति, उदाहरणं स्वीकृत्य पठ्यताम्। तथापि यत्र प्राकृताङ्ग अनुवादेन, प्राकृताङ्गं भवति यूपः, यूपमनूद्य विहितं धर्मविधानं नाम औदुम्बरत्वविधानं, धर्मविधानं तत्र तद्विधानं यावत् भवति, औदुम्बरत्वविधानं यावत् भवति तावत्पर्यन्तं कथं भावाकाङ्क्षा न निवर्तते। नाम पूर्वोक्तमेव पुनः उक्तं, यावत्पर्यन्तम् औदुम्बरत्वस्य अन्वयो न भवति, केवल यूपमात्रस्य अन्वये सत्यपि आकाङ्क्षा न शाम्यति, न शान्ता भवति। तर्हि किम्? अतः विकृतेः आकाङ्क्षावत्वात्
अंतराले विहितस्य अपि अपूर्वांगस्य भाव्याकांक्षा सत्वात् युक्तं तस्य प्रकरणात् विकृत्यर्थत्वम्। नाम अत्र प्रथममङ्गं विहितं, तत्र किं जातं, यावत्पर्यन्तम् अत्र धर्म विशेषगुणः विहितः तस्य अन्वयपर्यन्तम् आकाङ्क्षा भवति। अत्रापि प्राकृताङ्गमनूद्य कश्चन धर्मः विहितः, तादृशधर्मान्वयपर्यन्तं विकृतेः आकाङ्क्षा अस्ति। अत्रापि आकाङ्क्षा अस्ति, अत्रापि आकाङ्क्षा अस्ति, नाम मध्ये कुतः आकाङ्क्षा न भवति इति अत्रापि आकाङ्क्षा भवति इति उच्यते खलु। प्रथमविषये आकाङ्क्षा, तृतीयविषये आकाङ्क्षा, किमर्थं द्वितीयविषये आकाङ्क्षा नास्ति? यद्यपि तूष्णीं विहितं, तत्र प्राकृताङ्गम् अनूद्य किमपि न विहितं, तूष्णीं विहितं, नूतनतया विहितं, तथापि एतद्विषये अपि आकाङ्क्षा भवति। प्रायपाठः इति शब्दः श्रुतो वा? आगतं वा पूर्वं? नागतम्, अग्रे आयाति। नाम समानरूपेण पाठः, नाम एतद्विषये अपि आकाङ्क्षा अस्ति, एतद्विषये अपि आकाङ्क्षा, तर्हि अत्रापि आकाङ्क्षा स्यात् इति कल्प्यते। तदेव उच्यते विकृतेः आकाङ्क्षावत्वात् अंतराले विहितस्यापि अपूर्वाङ्गस्य, अंतराले नाम मध्ये विहितस्य अपूर्वाङ्गस्य भाव्याकाङ्क्षावत्वात्, भाव्याकाङ्क्षा नाम भाव्याकाङ्क्षा, भाव्यं, भाव्याकाङ्क्षा नाम चतुर्थी आकाङ्क्षा वा नूतनाकाङ्क्षा? साध्याकाङ्क्षा, भाव्यं, प्रयोजनं, फलं सर्वं समानार्थकं खलु। तर्हि भाव्याकाङ्क्षा नाम साध्याकाङ्क्षा। कस्य साध्याकाङ्क्षा? अपूर्वाङ्गस्य साध्याकाङ्क्षा। विकृतेः आकाङ्क्षा अस्ति अङ्गविषये, प्रथमाङ्गविषये आकाङ्क्षा अस्ति, तृतीयाङ्गविषये आकाङ्क्षा अस्ति, तर्हि तृतीय मध्य विद्यमानाङ्गविषये अपि आकाङ्क्षा इति कल्पितम्, एका आकाङ्क्षा जाता। अपूर्वाङ्गस्यापि आकाङ्क्षा अस्ति, मम भाव्यं किम् इति, तर्हि आकाङ्क्षा द्वयम् आगतं, विकृतेरपि आकाङ्क्षा, अपूर्वाङ्गस्यापि आकाङ्क्षा, तर्हि आकाङ्क्षा द्वयमस्ति, नाम तत्र किं जातं, प्रकरणमस्ति। अतः विकृतेः आकाङ्क्षावत्वात् अंतराले विहितस्यापि अपूर्वाङ्गस्य भाव्याकाङ्क्षा सत्वात् युक्तं तस्य प्रकरणात् विकृत्यर्थत्वम्। यथा आमन होमेषु, आमन होमः विहितः विकृतौ, विधायकवाक्यं किम्? आमनमस्य देवाः इति तिस्राहुतिर्यजो जुहोति इति वाक्यं। कुत्र अस्ति तत्? विकृति पार्श्वे अस्ति। एतद् यागचित्रमस्ति खलु, तद् विकृतिः इति स्वीक्रियताम्। विकृति पार्श्वे विहितमस्ति, अपूर्वाङ्गं विहितमस्ति, तद् तूष्णीं विहितम्। एतत् अस्य अङ्गं भवति इति किमपि प्रमाणं नास्ति, श्रुतिर्नास्ति, अनन्तरं वाक्यं नास्ति, लिङ्गं नास्ति, प्रकरणं नास्ति, किमपि नास्ति, तूष्णीम् एकम् अङ्गं पठितं, तिस्राहुतिर्जुहोति, आहुतित्रयं देयम् इत्येव उक्तं, तावदेव। तर्हि कस्य अङ्गम् इत्युक्ते विकृतेः एव अङ्गं। प्रमाणं किम् इत्युक्ते तत्र प्राकृतधर्मानुवादेन किञ्चित् अङ्गं विहितं पूर्वम्, अन्तेपि प्राकृतधर्मानुवादेन किञ्चित् अङ्गं विहितं, मध्ये विद्यमानं विकृतेः अङ्गम् इति स्वीक्रियते। एवं प्रकरणस्य तृतीयम् उदाहरणम् अवगतं वा? एतत् स्थानप्रमाणात् नास्ति। स्थानप्रमाणात् कुत्र भवति इत्युक्ते केवलं प्राकृतधर्मानुवादेन विद्यमानम् एकम् अङ्गमस्ति इति चिन्त्यताम्, तृतीयं नास्ति, केवलं प्रथमम् अङ्गमस्ति, अनन्तरं केवलम् अपूर्वाङ्गमस्ति, एतद्द्वयमेव अस्ति इति चिन्त्यताम्, तदा स्थानं भवति। किमर्थम्? एवम् इदानीं किं समानरूपेण पाठो नास्ति, केवलम् एकत्र आकाङ्क्षा नास्ति, समानता नागता। नो चेत् कदा भवति? एतद्द्वयमपि नास्ति इति चिन्त्यताम्, अत्र तु किमस्ति इत्युक्ते प्राकृतधर्मानुवादेन इति औदुम्बरत्वस्य उदाहरणं दत्तम्। औदुम्बरत्ववाक्यवत् वाक्यद्वयमस्ति, स्थानद्वयमस्ति। इदानीम् अत्र नम्बर् देयमासीत्, तदा सम्यक् भवति स्म। तर्हि तत्रापि औदुम्बरत्वस्य विधानवत् अस्ति, ब्लू कलर् यदस्ति तत्, अनन्तरं तृतीय ब्लू कलर् अपि
तद्वदेव औदुम्बरत्वविधानवद् अस्ति। अतः मध्ये विद्यमानं प्रकरणादेव गृहीतं भवति इति उदाहरणं दत्तं। तर्हि प्रकरणस्य तृतीयम् उदाहरणम् एतत्। ते हि प्राकृताङ्ग अनुवादेन विधीयमानयोः धर्मयोः अन्तराले विधीयन्ते इत्युक्तं तन्त्ररत्नादौ इति आस्तां तावत्। भवत्या प्रश्नः कृतः खलु, स्थानप्रमाणेन न भवति वा, प्रकरणप्रमाणस्य उदाहरणं कथम् इति खलु। तत्र ग्रन्थकारः प्रदर्शयति मद्विषये अयम् अस्मिन् ग्रन्थे एतत् प्रकटितमस्ति, प्रकाशितमस्ति। कुत्र? तन्त्ररत्नम् इति ग्रन्थः कश्चन, पार्थसारथि मिश्राणां। तत्र किमुक्तं? ते हि नाम एतादृश नूतन धर्मः प्राकृताङ्गानुवादेन विधीयमानयोः धर्मयोः अन्तराले विधीयन्ते, मध्ये विधीयन्ते। एतदेव उदाहरणं। विधीयन्ते इत्युक्तं तन्त्ररत्नादौ। तर्हि मया यदुक्तं तद् दुष्टं नास्ति, तस्मिन् ग्रन्थेपि एतद् निरूपितम् इति एकं प्रमाणं दत्तं। तर्हि प्रकरणमेव स्थानं नास्ति खलु। अनन्तरम् अग्रे गम्यताम्। अवान्तरप्रकरणं, प्रकरणस्य विभागद्वयमस्ति। किं किं? प्रकरणस्य विभागद्वयं किं? मुखम् उद्घाटयन्तु। महाप्रकरणम्, अवान्तरप्रकरणं। महाप्रकरणस्य लक्षणं किं दत्तं? फलभावना सम्बद्धं प्रकरणं महाप्रकरणं। फलभावना नाम शाब्दी भावना श्रुता, अनन्तरम् आर्थी भावना श्रुता। फलभावना नाम तृतीया भावना वा? तर्हि का भावना? फलभावना, फलबोधकवाक्ये विद्यमाना भावना। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत, अग्निहोत्रं जुहुयात् स्वर्गकामः। एतादृशवाक्यानि किं कुर्वन्ति? फलं बोधयन्ति। शारीर्या वृष्टिकामो यजेत खलु। वायव्यं श्वेतमालवेत भूतिकामः। एतादृशवाक्येषु फलं निर्दिष्टम्। एतादृशफलबोधकवाक्ये या भावना अस्ति सा फलभावना खलु। तदेव उच्यते फलभावनायाः अन्तराले, अन्तराले नाम मध्ये यत् अङ्गभावनायाः प्रकरणम्। अङ्गभावना नाम, अङ्गभावना नाम का? अङ्गबोधकवाक्ये विद्यमाना भावना। समिधो यजति, एतत् प्रयाजरूपम् अङ्गं बोधयति। समिधो यजति, यजति इत्यत्र तत्प्रत्ययस्य अर्थः भवति भावना। अङ्गबोधकं वाक्यम् एवं भावना अस्ति, अङ्गभावना जाता खलु। अङ्गभावना, अङ्गभावनायाः प्रकरणं तत् अवान्तरप्रकरणं खलु। तर्हि एतत् सुलभेन चिन्त्यताम्। फलबोधकवाक्ये या भावना अस्ति तत्सम्बद्धं प्रकरणं महाप्रकरणम्। अङ्गबोधकवाक्ये या भावना अस्ति तत्सम्बद्धं प्रकरणम् अवान्तरप्रकरणम्। तच्च अभिक्रमणादीनां प्रयाजादिषु विनियोजकम्। एतत् कथं ज्ञायते? महाप्रकरणं किम्, अवान्तरप्रकरणं किम्, कथं ज्ञायते? इदानीम् एतत् स्वीक्रियताम्। अयं विश्वविद्यालयः अस्ति खलु, एतत् महाप्रकरणम्। अत्र एतत् शिक्षासङ्कुलः अस्ति खलु, एतत् किम्, अवान्तरप्रकरणं। डिपार्ट्मेण्ट् के एतत् किं करोति? एतत् मम इति स्वीकरोति खलु। एतत् फ्याकल्टी किं करोति? एतत् मदीय, एतत् सर्व डिपार्ट्मेण्ट् मदीयं, दर्शन फ्याकल्टी मदीयम्, एतत् सर्वं स्वीकरोति। अनन्तरं शिक्षा फ्याकल्टी अस्ति खलु, तत्र किं क्रियते? तत्र यत् BEd डिपार्ट्मेण्ट् अस्ति, MEd डिपार्ट्मेण्ट् अस्ति, तत्सर्वं किम्, एतत् मदीयम् इति तत् फ्याकल्टी स्वीकरोति। एवं तदम् एकम् अवान्तरप्रकरणम्, एतदेकम् अवान्तरप्रकरणं खलु। महाप्रकरणं किम्? एतत् विद्यापीठं महाप्रकरणं खलु, सर्वं मदीयम् इति स्वीकरोति। परन्तु कं स्वीकरोति? केवलं फ्याकल्टी द्वयं स्वीकरोति अङ्गत्वेन खलु, डिपार्ट्मेण्ट् न स्वीकरोति। डिपार्ट्मेण्ट् कस्य अङ्गं? फ्याकल्टी द्वयस्य अङ्गं खलु, फ्याकल्टी द्वयस्य अङ्गं डिपार्ट्मेण्ट्। अनन्तरम् अयं विश्वविद्यालयः महाप्रकरणम्। एतत् किं करोति? केवलं
फ्याकल्टी द्वयं गृह्णाति, एतद्वयं मम अङ्गं, मदीयम् अङ्गम्, एतद्वयम् इति। एवमेव किं वेदेपि भवति। दर्शपूर्णमासप्रकरणं दृष्टं। दर्शपूर्णमासप्रकरणे एकम् अङ्गं पठितमस्ति, समिधो यजति, प्रयाजानां विधानमस्ति। प्रयाजः मदीयम् अङ्गम् इति। तर्हि दर्शपूर्णमासस्थाने किमस्ति? अयं विश्वविद्यालयः। विश्वविद्यालयस्थाने दर्शपूर्णमासयागं स्वीक्रियताम्। अनन्तरं फ्याकल्टी स्थाने अनुयाजा, प्रयाजः, अनुयाजा इत्यादिकम्। अनन्तरम् अनुयाजस्य अङ्गं यदस्ति डिपार्ट्मेण्ट्, तत्र अभिक्रमणं स्वीक्रियताम्। अभिक्रमणं किं? डिपार्ट्मेण्ट् यदस्ति एतद् यूनिवर्सिटी अङ्गं नास्ति, साक्षात् अङ्गं नास्ति खलु। डिपार्ट्मेण्ट् फ्याकल्टी प्रति अङ्गम्। एवम् अभिक्रमणं यदस्ति तत् प्रयाजं प्रति अङ्गं खलु। प्रयाजः कं प्रति अङ्गं? दर्शपूर्णमासौ प्रति अङ्गं। दर्शपूर्णमासयागं प्रति अङ्गं प्रयाजः, प्रयाजं प्रति अङ्गम् अभिक्रमणम्। एतत् शरीरस्य अङ्गं भवति अयं हस्तः, हस्तस्य अङ्गं भवति एवम् अङ्गुली इत्यादिकं खलु, नखः इत्यादिकम्। एतत् साक्षात् शरीरस्य अङ्गं नास्ति, एवं स्वीक्रियताम्। तर्हि कस्य किम् अङ्गम् इति कथं ज्ञायते? इदानीम् अभिक्रमणं प्रकरणस्य अङ्गं नास्ति वा? डिपार्ट्मेण्ट् विश्वविद्यालयस्य साक्षात् अङ्गं नास्ति वा? इत्युक्ते तत्र किञ्चित् प्रमाणं दर्शयन्ति। यथा अभिक्रमणादीनां प्रयाजादिषु विनियोजकम्। अभिक्रमणम् अङ्गं, कं प्रति अङ्गं? प्रयाजं प्रति अङ्गं। तत् कथं ज्ञायते? डिपार्ट्मेण्ट् विश्वविद्यालयस्य अङ्गं नास्ति, फ्याकल्टी प्रति अङ्गं खलु। कथं ज्ञायते इत्युक्ते सन्दंशेन ज्ञायते। सन्दंशः नाम एतत् चित्रमस्ति खलु, पार्श्वद्वये ग्रहीतुं शक्यते। एतत् किं करोति? एतत् मदीयम् इति स्वीकरोति खलु। तद्वदेव सन्दंशो नाम तादृश आकारेण भवति। पक्षद्वये ग्रहणं, प्रकारद्वयेन ग्रहणं। प्रयाजाः पञ्चप्रयाजाः विहिताः। प्रयाजम् उद्दिश्य केवलं अभिक्रामं जुहोति इति पठितम्। अभिक्रमणं कर्तव्यम्। अभिक्रमणं नाम किञ्चित् गमनं, किञ्चित् होमपार्श्वे गत्वा आहुतिः देया भवति, तादृश अभिक्रमणं कर्तव्यं। तर्हि अभिक्रमणं कं प्रति अङ्गं? प्रयाजं प्रति अङ्गं। किमर्थं? प्रयाजस्य अङ्गद्वयमस्ति, तत् येल्लो आकारः अस्ति खलु, येल्लो कलर्, तत् प्रयाजस्य अङ्गम् इति स्वीक्रियताम्। प्रयाजस्य अङ्गद्वयं, तन्मध्ये यत् अभिक्रमणं पठितमस्ति तत् प्रयाजं प्रत्येव अङ्गं। किमर्थम्? एतद् अङ्गद्वयं गृह्णाति अभिक्रमणं प्रयाजस्य अङ्गं। डिपार्ट्मेण्ट् स्थाने अभिक्रमणम् अस्ति, फ्याकल्टी स्थाने प्रयाजाः सन्ति। अनन्तरं विश्वविद्यालयस्य स्थाने दर्शपूर्णमासयागः अस्ति। एवम् अप्लै क्रियताम्, समन्वयो भवति। सन्दंशेन ज्ञायते, सन्दंशः प्रमाणम्। तदभावे सन्दंशाभावे अविशेषात् सर्वेषां फलभावना कथं भावेन ग्रहणात्। सन्दंशो नास्ति चेत् किं भवति स्म? सन्दंशः प्रमाणम् इति दर्शितम्। यदि सन्दंशो न स्यात् तर्हि किं भवति? महाप्रकरणं सर्वं गृह्णाति। नाम प्रयाजमनूद्य एकमेव अङ्गं विहितम् इति चिन्त्यताम्। इदानीम् अङ्गद्वयं विहितम् इति दर्शितं, यो वै प्रयाजानाम् इति दृश्यते खलु। तदेकमङ्गं समानयते जुह्वाम् इति एकम् अङ्गम्। एवम् अङ्गद्वयं प्रयाजमनूद्य विहितम्। अङ्गद्वयं नास्ति, एकमेव अङ्गम् अस्ति इति चिन्त्यताम्। तदा किं भवति? महाप्रकरणं सर्वं मदीयम् इति। यूनिवर्सिटी किं करोति? सर्वं मदीयम्। डिपार्ट्मेण्ट् वा भवतु, फ्याकल्टी वा भवतु, सर्वं मदीयम् इति स्वीकरोति। परन्तु इदानीं किमस्ति? सन्दंशो अस्ति।
नाम प्रयाजस्य अङ्गद्वयमस्ति, अतः तन्मध्ये पतितं प्रयाजस्यैव अङ्गं भवति। अनन्तरं सन्दंशः नाम किम्? सन्दंशो नाम सुलभेन एतद् आकारविशेषः तदेव शास्त्रे निरूप्यते। सन्दंशो नाम एकाङ्गानुवादेन विधीयमानयोः अङ्गयोः अन्तराले विहितत्वम्। सन्दंशः किम्? एकम् अङ्गम् अनूद्य। एकम् अङ्गं किम् अत्र? प्रयाजः। प्रयाजः दर्शपूर्णमासयोः एकम् अङ्गं खलु। पञ्चप्रयाजाः मिलित्वा एकम् अङ्गं भवति प्रयाजः इति। प्रयाजरूपम् एकम् अङ्गम् अनूद्य विधीयमानयोः अङ्गद्वयं विहितं, विधीयमानयोः अङ्गयोः द्वित्वमस्ति, नाम अङ्गद्वयं विहितं प्रयाजम् अनूद्य। येल्लो आकारेण दर्शितं खलु। यो वै प्रयाजानाम् इति अस्ति, अनन्तरं ग्रन्थेपि स्यात्, ग्रन्थेपि अस्ति, अग्रे अस्ति, एकवारं पठामः ज्ञायते। अङ्गयोः अन्तराले विहितत्वम्, अन्तराले मध्ये यद् विहितमस्ति तत् सन्दंशः इति उच्यते। नाम पात्रग्रहणं कथं क्रियते? उष्णपात्रम् अस्ति इत्युक्ते ग्रहणं कथं क्रियते? सन्दंशेन गृह्यते खलु, तद्वत् एतत् किं करोति? अङ्गद्वयं सर्वं मत्सम्बद्धम् इति। यथा उदाहरणं दीयते, तद्धि उदाहरणं समानयते उपभृतः इत्यादिना प्रयाजानुवादेन किञ्चिदङ्गं विधाय विधीयते। समानयते उपभृतः, उपभृत् नाम पात्रविशेषः, तत्र घृतं भवति, उपभृत् पात्रे घृतं भवति। प्रयाजस्य अनुष्ठानावसरे उपभृत् पात्रात् घृतं स्वीकर्तव्यं। यदा अतिहाय इडो इति अस्ति, नाम समिदो यजति, तनूनपातं यजति, इडो यजति, तृतीयस्थानीयं। प्रयाजत्रयं हुत्वा किं कर्तव्यम्? अनन्तरम् आज्यं स्वीकर्तव्यं। कस्मात् स्वीकर्तव्यम्? उपभृत् पात्रात् स्वीकर्तव्यं खलु। तर्हि कम् उद्दिश्य विहितं? प्रयाजम् उद्दिश्य एकम् अङ्गं विहितम्। अग्रे अस्ति किञ्चिदङ्गं विधीयते पश्चात् अपि प्रयाजानुवादेन। पश्चात् किञ्चिदङ्गं नाम अभिक्रामं जुहोति इति किञ्चिदङ्गं विहितम्। अनन्तरं पश्चात्, अनन्तरं तृतीयस्थाने प्रयाजानुवादेन पुनः प्रयाजम् अनूद्य विहितं। किं? यो वै प्रयाजानां मिथुनं वेद। द्वयोः प्रयाजयोः मिथुनं, समिद्यागस्य अनन्तरं तनूनपातयागस्य, एवं द्वयोर्मिथुनं, द्वयोर्द्वयोः एकः समूहः, एकं ग्रूप्, तत् कृत्वा एवं प्रयाजरूपेण एकम् अङ्गं विहितं। यो वै प्रयाजानां मिथुनं वेद इत्यादिना किञ्चिदङ्गं विधीयते। नाम प्रथममङ्गं प्रयाजमनूद्य विहितं, तृतीयमङ्गं प्रयाजमनूद्य विहितं, मध्ये तूष्णीं विहितम्। अतः प्रयाजाङ्गमध्ये पठितम् अभिक्रमणम्। प्रयाजाङ्गं नाम प्रयाजाङ्गयोः मध्ये, अङ्गयोः मध्ये यत् पठितमस्ति अभिक्रमणम्। अभिक्रमणं नाम किञ्चित् क्रमणं, नाम किञ्चित् गमनम्। अभिक्रमणं तदङ्गं, तदङ्गं नाम प्रयाजं प्रति अङ्गं, तं प्रति अङ्गं, प्रयाजं प्रति अङ्गं भवति। किमर्थं? तत् कथं भावाकाङ्क्षायाः अशान्ते। कथं भावाकाङ्क्षा नाम इति कर्तव्यताकाङ्क्षा। कस्य इति कर्तव्यताकाङ्क्षा? प्रयाजानं खलु। प्रयाजानाम् आकाङ्क्षा अस्ति खलु। मया अपूर्वं दर्शपूर्णमासयागं प्रति उपकारं क्रियते, उपकारः क्रियते। मया दर्शपूर्णमासयागं प्रति उपकारः क्रियते, परन्तु मह्यं कः उपकरोति इति आकाङ्क्षा अस्ति खलु। मया सः क्रियते, परन्तु कथम् इति आकाङ्क्षा अस्ति। आकाङ्क्षायाम् अभिक्रमणं कृत्वा एतत् सर्वम् अभिक्रमणं प्रयाजं प्रति उपकरोति। कथं भावाकाङ्क्षाः अशान्तेः, तदेव श्लोके उक्तं। किं? परप्रकरणस्थानाम् अङ्गे श्रुत्यादिभिः त्रिभिः ज्ञाते पुनश्च तैरेव सन्दंशेन तदिश्यते। एतावता यदुक्तं तदेव उक्तं। परप्रकरणं नाम अन्यप्रकरणं, परः अन्यः, प्रयाजप्रकरणं नास्ति, अन्यप्रकरणं। कस्य प्रकरणं?
दर्शपूर्णमासप्रकरणं विचार दर्शपूर्णमासप्रकरणे विचारः खलु। तर्हि प्रयाजापेक्षया अन्यः भवति, परः भवति दर्शपूर्णमासयागः खलु। तत्प्रकरणं दर्शपूर्णमासप्रकरणं। दर्शपूर्णमासप्रकरणस्थानाम् अंगे ज्ञाते अंगत्वम् अवगतं। केन अंगत्वम् अवगतं? श्रुत्यादिभिः त्रिभिः। श्रुतिः, लिंगम, वाक्यम, येभिः अंगत्वं ज्ञातं चेत् नाम किं? समानेते जुह्वामिति श्रुत्यादिभिः ज्ञातं। प्रथमम् अङ्गमस्ति श्रुत्यादिभिः ज्ञातं। श्रुत्या लिंगेन वा वाक्येन वा। यतोहि समानेते जुह्वाम् उपवृताः इति इत्यादि अस्ति खलु। प्रयाज शब्दाः सन्ति। तर्हि वाक्यप्रमाणेन वा श्रुत्या वा किं ज्ञातं? प्रयाजं प्रति अंगम् इति ज्ञातं। तृतीयमपि ज्ञातं श्रुत्यादिभिः त्रिभिः। एवं अंगे ज्ञाते पुनश्च तैरेव संदंशेन तदिश्यते। संदंशेन किं क्रियते? प्रयाजं प्रति अंगम् इति स्वीक्रियते इति श्लोके उक्तम्। न च अंगभावनायाः कथं भावाकांक्षा भावात् कथं प्रयाज भावना कथं भावेन अभिक्रमणं गृह्यते इति वाच्यम्। पुनः प्रश्नः क्रियते, कथं भावाकांक्षा कुत्र अस्ति इति उक्तं पूर्वं प्रकरणनिरूपणावसरे। प्रधानभावनायाः कथं भावाकांक्षा अस्ति। किमर्थं? प्रधानयागः किं करोति? फलं यच्छति। फलं कदा भवति? कश्चित् उपकरोति चेत् फलं भवति खलु। केवलं प्रधानमात्रं फलं दातुम् असमर्थं भवति, उपकारकः अपेक्षते। तर्हि तत्र आकांक्षा, तृतीयाकांक्षा अस्ति इति कर्तव्यताकांक्षा। एतत्तु अङ्गं खलु, अङ्गं फलं न यच्छति। तर्हि अत्र कथं भावाकांक्षा खलु। अंगभावनायाः कीदृशी आकांक्षा, कथं भावाकांक्षा न भवति खलु, केवलं प्रधानमात्रस्य भवति खलु इति प्रश्नः। ननु अंगभावनायाः, अंगभावना नाम प्रयाजभावना, समिदो यजति इत्यत्र विद्यमाना भावना। प्रयाजभावनायाः कथं भावाकांक्षा भावा, कथं भावाकांक्षा नाम इति कर्तव्यताकांक्षा। इति कर्तव्यताकांक्षा नास्ति इत्यतः कथं प्रयाजभावना कथं भावेन, प्रयाजभावना कथं भावेन, कथं भावना नाम इति कर्तव्यता खलु। इति कर्तव्यता कथं भावेन अभिक्रमणं गृह्यते। इति कर्तव्यतात्वेन अभिक्रमणस्य ग्रहणं कथं भवति इति प्रश्नः। समाधानं दीयते, भावना साम्येन सर्वत्र कथं भावाकांक्षायाः सत्त्वात्। किमुक्तं? किं समाधानं दत्तं? भावना साम्येन सर्वत्र कथं भावाकांक्षायाः सत्त्वात्। सुलभमस्ति। किमुक्तं? साम्यं नाम समता खलु। नाम प्रधानभावनया साकम् अस्यापि समता अस्ति, सिमिलारिटी खलु। तद्वदेव अस्ति अत्रापि सापि भावना, इयमपि भावना। भावना इत्युक्ते आकांक्षात्रयं। पूर्वमुक्तं भावना निरूपणावसरे भावना वा तर्हि आकांक्षात्रयमस्ति। तर्हि भावना साम्यात् नाम पूर्वं या भावना उक्ता तद्वदेव इयमपि भावना अस्ति। भावनाद्वये साम्यमस्ति। अतः भावना साम्येन सर्वत्र कथं भावाकांक्षायाः सत्त्वात्। कथं भावाकांक्षा अवश्यं भवति। भावना इत्युक्ते प्रधानभावना वा भवतु, अंगभावना वा भवतु, या कापि वा भावना भवतु, परन्तु आकांक्षात्रयं भवति। केवलं प्रधानभावने पूर्वम् उक्तं खलु, न कुलधर्मः खलु। केवलं प्रधानभावनायामेव आकांक्षात्रयम् इति कुलधर्मो नास्ति, है कि नहीं। एक ही भावना में, प्रधान भावना में ही 3 आकांक्षा है, अंग भावना में आकांक्षा नहीं है कि नहीं। ऐसा नहीं है। भावना है क्या है? तो 3 आकांक्षा है। अनन्तरं प्रयाजैः तर्हि कथं ज्ञायते तत्सर्वम् इत्युक्ते, प्रयाजैः अपूर्वं कृत्वा यागोपकारं भावयेत् इत्युक्ते। प्रयाजैः किं कर्तव्यं? प्रयाजानाम् अनुष्ठानं कर्तव्यं। तेन किं भवति? अपूर्वं भवति। प्रयाजेन अपूर्वं भवति। अपूर्वं कुत्र गच्छति इत्युक्ते प्रधान फलापूर्वं प्रति गच्छति। फलापूर्वेण साकं मिलितं भवति।
प्रयाजैः अपूर्वं कृत्वा यागोपकारं भावये। यागः कः? दर्शपूर्णमासयागः। प्रयाजानाम् अनुष्ठानं कृत्वा अपूर्वस्य सम्पादनं कर्तव्यम्, अपूर्वसिद्धिः कर्तव्या। अनन्तरं यागोपकारं भावये। दर्शपूर्णमासयागं प्रति उपकारः कर्तव्यः इत्युक्ते यः नाम न जानाति प्रयाजैः अपूर्वं कर्तुं तस्य अस्ति एव कथं भावाकाङ्क्षा। कथं भावाकाङ्क्षा नाम केवलं प्रयाजानाम् अनुष्ठानं कर्तव्यम् इत्येव ज्ञायते। प्रयाजानाम् अनुष्ठानं कथम् इति न ज्ञायते। येन न ज्ञायते सः पृच्छति मया प्रयाजानाम् अनुष्ठानं कर्तव्यं, परन्तु कथम्? इदानीं किम्? एकं नूतन बैक् आनीतम् इति चिन्त्यताम्। सर्वदा एकं बैक् एकः चालयति, द्विचक्रिकां चालयति सर्वदा, तद्विषये क्लेशो नास्ति। नूतनं बैक् आनीतं, तत्र कथं ग्रहीतव्यम् एवम् इत्यादिकम् आकारेण ग्राह्यं भवति कदाचित्, सर्वैः सामान्याकारेण गृह्यते। बहुभिः सर्वदा नूतनं भवति, एतादृशरूपेण भवति। कुत्र स्टार्ट् कर्तव्यं, कुत्र गियर् स्थापनीयम् इत्यादिकं किमपि न ज्ञायते। तस्मिन् समये पृच्छते मया कथं चालनीयं, साध्यं किम्? उत्तरदेशप्राप्तिः, बेङ्गलूरुगमनं वा चेन्नैगमनं वा तत्सर्वं किं साध्यम्। अनन्तरं सैकल् वा कार् वा बैक् वा एतत् सर्वं किं साधनम्। अनन्तरं मया कथं चालनीयं, मया साध्यं प्रति गन्तव्यं, परन्तु कथं चालनीयम् इति आकाङ्क्षा भवति। सर्वत्र आकाङ्क्षा इयम् आकाङ्क्षा भवति खलु। यत्किमपि कार्यं भवतु, परीक्षां स्वीकरोतु, तत्रापि भावना अस्ति, परीक्षां लिखतु इत्युक्ते भावना अस्ति खलु। भावना क्रिया या कापि वा क्रिया भवतु, भावना भवति। साध्यं किम्? अङ्कप्राप्तिः। परीक्षालेखनं किं? साधनं। तत्पूर्वं यत् क्रियते पठनं वा अनन्तरं सज्जीकरणं खलु, पेपर्स् इत्यादिकं स्वीकृत्य गम्यते खलु परीक्षां प्रति। हाल् टिकेट् स्वीकर्तव्यम् इत्यादिकं यदस्ति, लघु लघु क्रिया या अस्ति तत्सर्वम् इति कर्तव्यं खलु। एवमेव यः परीक्षां यदा बैक् चालनं न जानाति सः पृच्छति मया कथं चालनीयं खलु। एवमेव प्रयाजस्य अनुष्ठानावसरे यः प्रयाजस्य अनुष्ठानं कथम् इति यः न जानाति तेनापि प्रश्नः क्रियते मया कथम् अनुष्ठेयं, तदेव वदति। यो नाम न जानाति प्रयाजैः अपूर्वं कर्तुं तस्य अस्ति कथं भावाकाङ्क्षा। कथं भावाकाङ्क्षा नाम इति कर्तव्यताकाङ्क्षा। किं केन कथं, कथम् एभिः अपूर्वं कर्तव्यम्। एभिः नाम प्रयाजैः खलु। प्रयाजानाम् अनुष्ठानं मया क्रियते, परन्तु कथं कर्तव्यं, कथम् अपूर्वसिद्धिर्भवति, कथं क्रियते चेदेव प्रयाजद्वारा अपूर्वस्य प्राप्तिर्भवति इति आकाङ्क्षा। सा च सन्दंशपतितैः वाचनिकैः स्मार्तैश्च आचमनादिभिः शाम्यति। कथं शाम्यते? प्रयाजानाम् अनुष्ठानं कथम् इति आसीत् खलु। अनन्तरं किं? यदा आकाङ्क्षा भवति, आकाङ्क्षायाः शमनं कथं भवति इत्युक्ते सन्दंशपतितैः वाचनिकैः। वाचनिकं नाम वाक्येन यदुक्तमस्ति, वचनेन यदुक्तमस्ति, सन्दंशपतितं यदस्ति तैः। अनन्तरं स्मार्तैर्वा, एतत्तु श्रुत्या उक्तम्, अविक्रामं जुहोति इति श्रुत्या उक्तं। कदाचित् श्रुतौ नोक्तम् इति चिन्त्यतां, स्मृतौ उक्तमस्ति, तदपि स्वीकर्तुं शक्यते। आचमनम्, आचान्तेन कर्म कर्तव्यम् इत्यादिकं यदस्ति, आचमनं कर्तव्यम् इत्यादिकं यदस्ति तत्सर्वम् अत्र स्वीकर्तव्यं। स्मार्तैश्च आचमनादिभिः, अत्रैव दत्तम्, आचमनादिभिः शाम्यति, शमनं भवति खलु। तदभावे तर्हि किमपि न पठितम् इति स्वीक्रियताम्। प्रयाजस्य अनुष्ठानं विहितं, प्रयाजानाम् अनुष्ठानं कर्तव्यं, प्रधानस्य यदङ्गमस्ति तस्य अनुष्ठानं कर्तव्यम् इत्युक्तं, परन्तु कथम् इति नोक्तम्। अत्र किमुक्तं? दर्शपूर्णमासार्थं प्रयाजानाम् अनुष्ठानं, प्रयाजार्थम् अभिक्रमणस्य अनुष्ठानम् इति उक्तमस्ति। कदाचित् अभिक्रमणस्थाने किमपि नास्ति इति चिन्त्यते, केवलं समिदो यजति इत्येव अस्ति, कथम् इति नोक्तं। तदा कथम् अनुष्ठानम् इत्युक्ते अग्रे वदति। सा च सन्दंशपतितैः वाचनिकैः स्मार्तैश्च आचमनादिभिः शाम्यति। तदभावे, अग्रे उच्यते, तदभावे नाम अभिक्रमणमपि नास्ति,
सन्दंशपतितं नास्ति, स्मृत्यापि नोक्तं। तदा किं क्रियते इत्युक्ते स्वरूपनिष्पादनेन दर्वीहोमन्यायेन निवर्तते। स्वरूपनिष्पत्ति, स्वरूपं नाम आकारस्य निष्पत्ति। यागस्य स्वरूपं किम्? उत्पत्तिविधिः अधीता, पूर्वम् उत्पत्तिविधिः आगता, तत्र उक्तं यागस्य स्वरूपं द्रव्यं देवता च, यागस्य द्वे रूपे, द्रव्यं देवता च इत्युक्तं। तद् यागस्य स्वरूपं। देवतोद्देशेन द्रव्यत्यागः यागः। देवतामुद्दिश्य किञ्चित् द्रव्यस्य त्यागः क्रियते चेत् तत् सः यागो भवति। तर्हि यागस्य निष्पत्तिः कथं? देवतोद्देशेन द्रव्यत्यागः क्रियते चेत् यागस्य स्वरूपम् आगतं। तावत् स्वरूपमात्रेण अलं भवति। यदि अभिक्रमणम् इत्यादिकं किञ्चित् गन्तव्यं खलु, अभिक्रमणं नाम तादृशं किमपि नास्ति चेत् केवलं देवतोद्देशेन द्रव्यत्यागः कर्तव्यः, समाप्तम्। अन्यस्य कस्यापि विशिष्टस्य अनुष्ठानं नास्ति। यागस्य स्वरूपं नाम देवतोद्देशेन द्रव्यत्यागः, द्रव्यत्यागं कृत्वा समापनीयम्, अन्यत् किमपि नाचरणीयम्। तदेव उच्यते स्वरूपनिष्पादनेन। तत्र दृष्टान्तः कः? दर्वीहोमन्यायेन। दर्वीहोमन्यायः दीयते अत्र। कथं? दर्वीहोमेषु हि स्वरूपनिष्पादन अतिरिक्तः तथा व्यापारः न श्रूयते। दर्वीहोमस्य अनुष्ठानं यदा कर्तव्यं तदा कथं कर्तव्यं? तस्य उपकारकं किम् इत्युक्ते तत्र किमपि न पठितं। तर्हि किं कर्तव्यं? देवतोद्देशेन द्रव्यत्यागः कर्तव्यः जातः, तावदेव। द्रव्यहोमादिषु स्वरूपनिष्पादन अतिरिक्तः तथा व्यापारः न श्रूयते। अत्र तु तथा व्यापारः नाम तादृशव्यापारः। अत्र तादृशव्यापारः कः? अभिक्रमणं। परन्तु दर्वीहोमे किं जातम्? एतादृशम् अङ्गं न पठितम्। नापि अतिदेशेन तत्प्राप्तिः। अतिदेशादपि प्राप्तिर्न भवति। किमर्थम्? अतिदेशात् प्राप्तुं शक्यते खलु। यदि अङ्गं न स्यात् तर्हि अतिदेशात् प्राप्तिर्भवति खलु इत्युक्ते नास्ति। नापि अतिदेशेन तत्प्राप्तिः। तत्प्राप्तिः नाम अङ्गप्राप्तिः। किमर्थं? यागीयानां वा धर्माणां तावत् न अतिदेशः, यागत्वेन होमत्वेन वैलक्षण्यात्। तर्हि सर्वेषां होमानां प्रकृतिः का? पूर्वं ज्ञातं वा? प्रकृतिः विकृतिः इति बहुधा आगतं। सर्वेषां होमानां प्रकृतिः अग्निहोत्रम्। अग्निहोत्रं सर्वेषां होमानां प्रकृतिः। सर्वेषां यागानां प्रकृतिः अथवा इष्टीनां प्रकृतिः, सर्वासाम् इष्टीनां प्रकृतिः दर्शपूर्णमासौ। सर्वेषां पशुयागानां प्रकृतिः अग्निशोमीया। सर्वेषां सोमयागानां प्रकृतिः ज्योतिष्ठोम नाम सर्वे सोमयागाः। सोमयागेषु 7 प्रकाराः भवन्ति। अग्निष्ठोम, अत्यग्निष्ठोम इत्येवं प्रकारेण 7 प्रकारकसोमयागाः सन्ति। तर्हि कः सोमयागः? अग्निष्ठोमः। अग्निष्ठोमः इति सोमयागस्य प्रथमा संस्था। अग्निष्ठोमः एव सर्वेषां सोमयागानां प्रकृतिः। तर्हि अत्र यस्मात् कस्माचित् धर्माणाम् अतिदेशो भवति खलु इत्युक्ते न भवति। किमर्थं? यागीयानां धर्माणां, यागस्य धर्मं स्वीकरोतु इत्युक्ते धर्मः नाम अङ्गम्। अत्र धर्मः नाम वेदबोधितश्रेयस्साधनताको धर्मः इति उक्तं खलु। धर्मस्य लक्षणं किम् उक्तं? वेदप्रतिपाद्य प्रयोजनवदर्थो धर्मः, वेदबोधितश्रेयस्साधनताको धर्मः इत्यादिकम् उक्तं खलु। तत्सर्वं नास्ति। अत्र धर्मः नाम अङ्गम्। यागीयानां धर्माणां